श्रीगणेशसूक्तम् आतूनम् इद्रं क्षुमतं चित्रं ग्राभं सं गृभाय महाहस्ति दक्षिणेन विद्याहिं त्वां तुवि कूर्मितु विदेष्णं तुवीमघं तुविमात्रमवोभिः न हि त्वां शूरदेवान् मर्तासो दित्सतं भीमं न गां वारयते एतोन्विद्रं स्तवामेषानं वस्वः स्वराजं न राधसा मर्दिषन्नः प्रस्तोषधूपं गासि षच्छवत्सामं गीयमानम् अभिराध साजुगुरत् आनो वरदक्षिणेनाभि सव्येन प्रमृष इद्रं मानो वसो निर्भाग् उपक्रमस्वाबर दृशता दृष्णो जनानाम् अदाशूत्रस्य वेदः इद्रं यवुनुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सनुहि सद्यो जुवस्ते वाजाम् अस्मन्नभ्यं विश्वश्चद्राः वशेश्च मच्चु जरन्ते गणानात्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आ नः शृण्वन्नूतिभिः सीद सादनं नीषु सीद गणपते गणेषु त्वामुहुर्विप्रथमं कवीनां न ऋते त्वत्क्रियते किं चनारे महामर्कं मघवञ्चित्रमर्च अभिख्यानो मघवन्नादमानात् सखे बोधि वसुपते सखीनां रणं कृदि रणकृत् सत्य सुष्मा भक्ते चिदा भजा राये अस्मान्।